सिन्धूरारुणविग्रहां त्रिनयनां माणिक्यमौलिस्फुरत्तरानायकशेखरां स्मितमुखीमापीनवक्षोरुहां। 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 सिन्धूरारुणविग्रहां त्रिनयनां
विग्रहां त्रिनयनां माणिक्यमौलिस्फुरत्तरानायकशेखरां स्मितमुखीमापीनवक्षोरुहां सिन्धूरारुणविग्रहां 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 त्रिनयनां माणिक्यमौलिस्फुरत्तरानायकशेखरां
सिन्धूरारुणविग्रहां त्रिनयनां माणिक्यमौलिस्फुरत्तारानायकशेखरां स्मितमुखीमापि नवक्षोरुहाम् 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 सिन्धूरारुणविग्रहां त्रिनयनां माणिक्यमौलिस्फुरत्तारानायकशेखरां
निग्रहां त्रिनयनां माणिक्यमौलिस्फुरत् तारानायकशेखरां स्मितमुखीमापि नवक्षुरुरुहां सिन्धूरारुणविग्रहां त्रिनयनां माणिक्यमौलिस्फुरत् तारानायकशेखरां स्मितमुखीमापि नवक्षोरुहां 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 सिन्धूरारुणविग्रहां त्रिनयनां माणिक्यमौलिस्फुरत् तारानायकशेखरां स्मितमुखीमापि
माणिक्यमौलिस्फुरत्तारानायकशेखरां स्मितमुखीमापीनवक्षोरुहां सिन्धूरारुणविग्रहां त्रिनयनां माणिक्यमौलिस्फुरत्तारानायकशेखरां स्मितमुखीमापीनवक्षोरुहां सिन्धूरारुणविग्रहां त्रिनयनां माणिक्यमौलिस्फुरत्तारानायकशेखरां स्मितमुखीमापीनवक्षोरुहां सिन्धूरारुं निग्रहां त्रिनयनां माणिक्यमौलिस्फुरत्तारानायकशेखरां स्मितमुखीमापीनवक्षोरुहां सिन्धूरारुणविग्रहां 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 त्रिनयनां माणिक्यमौलिस्फुरत्तारानायकशेखरां स्मितमुखीमापीनवक्षोरुहां
स्मितमुखीमापि नवक्षोरुहां सिन्धूरारुणविग्रहां त्रिनयनां माणिक्यमौलिस्फुरत्तारानायकशेखरां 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 स्मितमुखीमापि नवक्षोरुहां निग्रहां त्रिनयनां माणिक्यमौलिस्फुरत्तारानायकशेखरां स्मितमुखीमापि नवक्षोरुहां सिन्धूरारुणविग्रहां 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 त्रिनयनां माणिक्यमौलिस्फुरत्तारानायकशेखरां स्मितमुखीमापि
स्मितमुखीमापीनवक्षोरुहां सिन्धूरारुणविग्रहां त्रिनयनां माणिक्यमौलिस्फुरत्तारानायकशेखरां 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 स्मितमुखीमापीनवक्षोरुहां निग्रहां त्रिनयनां माणिक्यमौलिस्फुरत्तारानायकशेखरां स्मितमुखीमापीनवक्षोरुहां सिन्धूरारुणविग्रहां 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 त्रिनयनां माणिक्यमौलिस्फुरत्तारानायकशेखरां स्मितमुखीमापीनवक्षोरुहां
स्मितमुखीमापि नवक्षोरुहाम् सिन्धूरारुणविग्रहां त्रिनयनां माणिक्यमौलिस्फुरत्तारानायकशेखरां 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 स्मितमुखीमापि
शेखरां स्मितमुखीमापीनवक्षोरुहां सिन्धूरारुणविग्रहां त्रिनयनां माणिक्यमौलिस्फुरत्तारानायकशेखरां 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 स्मितमुखीमापीनवक्षोरुहां निग्रहां त्रिनयनां माणिक्यमौलिस्फुरत्तारानायकशेखरां स्मितमुखीमापीनवक्षोरुहां सिन्धूरारुणविग्रहां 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 त्रिनयनां माणिक्यमौलिस्फुरत्तारानायकशेखरां स्मितमुखी
वक्षोरुहाम् सिन्धूरारुणविग्रहां त्रिनयनां माणिक्यमौलिस्फुरत्तारानायकशेखरां स्मितमुखीमापीनवक्षोरुहाम् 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 सिन्धूरारुणविग्रहां त्रिनयनां माणिक्यमौलिस्फुरत्तारानायकशेखरां स्मितमुखीमापीनवक्षोरुहाम्